अथ षष्ठोऽध्यायः। सूत उवाच एवं निशम्य भगवान् देवर्षेर्जन्म कर्म च भूयः पप्रच्छतं ब्रह्मन् व्यासः सत्यवती सुतः। व्यास उवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टभिस्तव वर्तमानो वयस्याद्ये ततः किमकरोद्भवान् स्वायम्भुवकया वृत्त्या वर्तितं ते परं वयः कथं चेदम् उदस्राक्षीः काले प्राप्ते कलेवरं प्राक्कल्पविषयामेतां स्मृतिं ते सुरसत्तमा न ह्येष व्यवधात् काल एष सर्वनिराकृतिः। नारद उवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टभिर्मम वर्तमानो वयस्याद्ये तत एतदकारशम् एकात्मजा मे जननी योषिन्मूढा च किङ्करी मय्यात्मजे अनन्यगतौ चक्रे स्नेहानुबन्धनम् सा स्वतन्त्रा न कल्पासीत् योगक्षेमं ममेच्छति ईशस्य हि वशे लोको योषा दारुमयी यथा अहं च तद्ब्रह्मकुले ऊशिवांस्तदपेक्षया दिग्देशकालाव्युत्पन्नो बालकः पञ्चहायनः एकदा निर्गतां गेहात् दुहन्तीं निशिगां पथि सर्पोदशत्पदा स्पृष्टः कृपणां कालचोदितः तदा तदहमीशस्य भक्तानां शम् अभीप्सतः अनुग्रहं मन्यमानः प्रातिष्ठं दिशमुत्तरां स्फीतां जनपदांस्तत्र पुरग्रामव्रजाकरान् खेटकर्वटवाटीश्च वनानि उपवनानि च चित्रधातुविचित्राद्रीन् इभ भग्नभुजद्रुमान् जलाशयान् शिवजलान् नलिनीः सुरसेविताः चित्रस्वनैः पत्ररतैः विभ्रमद्भ्रमरश्रियः नलवेणुशरस्तम्भ कुशकी च गगह्वरम् एक एवाति यातोऽहम् अद्राक्षम् विपिनं महत् घोरम् प्रतिभयाकारम् व्यालोलूकशिवाजिरम् परिश्रान्तेन्द्रियात्माहम् त्रिट्परीतो बुभुक्षितः स्नात्वा पीत्वा ह्रदे नद्या उपस्पृष्टो गतश्रमः तस्मिन् निर्मनुजेरण्ये पिप्पलोपस्तास्थितः आत्मनात्मानमात्मस्थम् यथा श्रुतम् अचिन्तयम् ध्यायतश्चरणाम्भोजम् भावनिर्जितचेतसा औत्कण्ठ्याश्रुकलाक्षस्य हृद्यासीन्मे शनैर्हरिः प्रेमातिभरनिर्भिन्न पुलकाङ्गो अतिनिर्वृतः आनन्दसम्प्लवे लीनो नापश्यम् उभयम् मुने रूपम् भगवतो यत्तद् मनःकान्तम् शुचापहम् अपश्यन् सहसोत्तस्ते वैक्लव्यात् दुर्मना इव तिदृक्षुः तदहम् भूयः प्रणिधाय मनोहृदि वीक्षमाणोऽपि नापश्यम् अवितृप्त इवातुरः एवम् यतन्तम् विजने मामाहागोचरो गिराम् गम्भीरश्लक्ष्णया वाचा शुचः प्रशमयन्निव हन्तास्मिन् जन्मनि भवान् मामाम् द्रष्टुमिहार्हति अविपक्वकषायानाम् दुर्दर्शोऽहम् कुयोगिनाम् सकृद्यद्दर्शितम् रूपम् एतत् कामायते नघा मत्कामः शनकैः साधुः सर्वान् मुञ्चति हृक्षयान् सत्सेवया दीर्घया ते जाता मयि दृढामतिः हित्वा वद्यमिमम् लोकम् गन्तामज्जनतामसि मतिर्मयि निबद्धेयम् न विपद्येत कर्हिचित् प्रजासर्गनिरोधेऽपि स्मृतिश्च मदनुग्रहात् एतावदुक्त्वोपरराम तन्महत्
भूतं नभोलिङ्गमलिङ्गमीश्वरम् अहं च तस्मै महतां महीयसे शीर्ष्णावनामं विदधेऽनुकम्पितः नामानि अनन्तस्य हतत्रपः पठन् गुह्यानि भद्राणि कृतानि च स्मरन् गां पर्यटन् स्तुष्टमनागतस्पृहः कालं प्रतीक्षन् विमदो विमत्सरः एवं कृष्णमतेर्ब्रह्मन् असक्तस्यामलात्मनः कालः प्रादुरभूत्काले तडित्सौदामनी यथा प्रयुज्यमाने मयितां शुद्धां भागवतीं तनुम् आरब्धकर्मनिर्वाणो न्यपतत् पाञ्चभौतिकः कल्पान्त इदमादाय शयानेऽम्भस्युदन्वतः शिशैषोः अनुप्राणम् विविशेऽन्तरहं विभोः सहस्रयुगपर्यन्ते उत्थायेदं सुसृक्षतः मरीचिमिश्रा ऋषयः प्राणेभ्योऽहं च जग्निरे अन्तर्बहिश्च लोकां स्त्रीन् पर्येमि अस्कन्दितव्रतः अनुग्रहान् महाविष्णोः अविघातगतिः क्वचित् देवदत्तामिमां वीणां स्वरब्रह्मविभूषितां मूर्छयित्वा हरिकथां गायमानः चराम्यहम् प्रगायत स्ववीर्याणि तीर्थपादः प्रियश्रवाः आहूत इव मे शीघ्रं दर्शनं याति चेतसि एतद्ध्यातुरचित्तानां मात्रा स्पर्शेच्छया मुहुः भवसिन्धुप्लवो दृष्टो हरिचर्यानुवर्णनम् यमादिभिर्योगपतैः कामलोभहतो मुहुः मुकुन्दसेवया यद्वत् तथात्माद्धानशाम्यति सर्वं तदिदमाख्यातं यत्पृष्टोऽहं त्वया नघा जन्मकर्म रहस्यं मे भवतश्चात्मतोषणम् सूत उवाच एवं सम्भाष्य भगवान् नारदो वासवीसुतम् आमन्त्र्य वीणां व्रणयन् ययौ यादृच्छुको मुनिः अहो देवर्षिः धन्योऽयं यत्कीर्तिं शार्ङ्गधन्वनः गायन्माद्यन्निदं तन्त्र्या रमयति आतुरं जगत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे षष्ठोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।